सत्तमा तावदृष्ट्वा तदातौ च स्वमात्रपितृरोजा महाशंशमापन्नो प्रकृतिपुरुषश्रुतो तदा वाणी समुत्पन्ना निर्गुणात्परमात्मना तपश्चैव प्रकर्तव्यम् ततः सृष्टिरनुत्तमा प्रकृति पुरुषावुचतुः तपस्तु स्थलं नास्ति कुत्रा वाभ्यां प्रभोस्तुना स्थित्वा तपः प्रकर्तव्यम् शमशाना न च शिव ततश्च तेजसः सारम् पञ्चक्रोशात्मकं शुभम् सर्वोपकारेण युक्तम् सुन्दरनगरं तथा निर्माय प्रेषितं तत्सत्स्वम् निर्गुणेन चिरेण च अन्तरिक्षे स्थितं तच्च पुरुषस्य समीपतः तदा